अनुष्ठान कर्मणि सांगद सिद्ध्यर्थं प्रथम दिन आरब्ध तृतीय दिन पर्यन्तं स्थापित मण्डप स्थापित दीप कलश गणेश चतुर्वेद ब्रह्मा विष्णु प्रजापति पूजन कर्मणि सांगद सिद्ध्यर्थं भगवती महाकाली महालक्ष्मी मा सरस्वती पूजन कर्मणि सांगद सिद्ध्यर्थं तथा च सर्वद भद्रमण्डल परि आवैत स्थापित देवी देवता पूजन कर्मणि सांगद सिद्ध्यर्थं तथा च गौडादि षोडश मातृका देवी पूजन कर्मणि हर हरिहर भगवान पूजन कर्मणि रुद्र अभिषेक कर्मणि सांगद सिद्ध्यर्थं तथा च सांगद सिद्ध्यर्थं तथा च स्थापित समस्त देवी देवता पूजन कर्मणि सांगद सिद्ध्यर्थं तथा च भगवान लक्ष्मी नारायण पूजन कर्मणि सांगद सिद्ध्यर्थं तथा च घृत तिल तण्डुल दशांशवन कर्मणि सांगद सिद्ध्यर्थं द्राक्षत पुष्प द्वारा यथामृत द्वारा कन्या कुमारी पूजन कर्म कर्तुं च वयं करिष्यामहे। छोडिदिनु त्यहीँनिर। अब सामग्रीहरू लिएर पूजा गर्नुहुन्छ, सामग्रीहरू लिएर पूजा गर्नुहुन्छ सबैतिर। कन्याकुमारीहरूलाई पूजा गर्ने। हरि ओम नमः दिव्यै नमः। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति च अष्टमं नवमं सिद्धात्री च नवदुर्गा प्रकीर्तिता पञ्चायि नामानि ब्रह्मणैव महात्मना। नवदुर्गा दिव्यै नमः। चन्दन बन्धन गरिदिनु, टीका लगाइदिनु। ॐ सर्वबाधा विनिर्मुक्त धनधान्य सुतान्वित मनुष्यो मत्प्रसादेन भविष्यति न संशय। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दात्री सहस्रा नमोस्तुते। जय तं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते। ल देवीलाई दिने सामग्रीहरू पनि दिनुभयो। दक्षिणा केही केही सामग्रीहरू पनि हजुर दिनु पर्दछ। भगवती मातालाई सबै दिनुहुन्छ सामग्रीहरू। केही कुरा प्रसाद पनि कन्या कुमारीहरूलाई दिनु होला। केही कुरा फल नैवेद्यहरू पनि केही दिनु होला। ॐ नमः फल नैवेद्यं निवेदयामि भगवती दिव्यै नमो नमः। ॐ कन्याकुमारी दिव्यै नमो नमः। हरि ॐ नमः। नाभ्यासिदन्तरिक्षगुंशुष्णर्भ्योः समवर्तता पद्म्यां भूमिदृशः श्रोत्रासभालोकान् कल्पयन्नः। नैवेद्य दिइसके पछाडि दक्षिणा द्रव्यहरू पनि भगवती मातालाई सन्देश दिने। हरि ओम महा हिरण्य गर्भः समवर्तताग्रे भूतस्य जातपतिरेक आसीत् सदाधार पृथिवीं विस्मै देवाय नविगाविरेम हिरण्य गर्भ गर्भस्थं हेम बीजं विभावसो अनन्त पुण्यफलदामद शान्तिं प्रयच्छ मे।